ॐ <Om> श्री सरस्वती महालक्ष्मी नमोस्तु ते विष्णुप्रिये महामाये महालक्ष्मी नमोस्तु ते कमले विमले देवी महालक्ष्मी नमोस्तु ते कारुण्यनिलये देवि महालक्ष्मी नमोस्तु ते दारिद्र्यदुःखशमनि महालक्ष्मी नमोस्तु ते श्रीदेवि नित्यकल्याणि महालक्ष्मी नमोस्तु ते समुद्रतनये देवी महालक्ष्मी नमोऽस्तु ते राजलक्ष्मी राज्यलक्ष्मी महालक्ष्मी नमोस्तु ते वीरलक्ष्मि विश्वलक्ष्मि महालक्ष्मी नमोऽस्तु ते मूकहन्त्रि मन्त्ररूपे महालक्ष्मी नमोस्तु ते महिषासुरसंहर्त्रि महालक्ष्मी नमोऽस्तु ते मधुकैठ महालक्ष्मी नमोऽस्तु ते शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते वैकुण्ठहृदयावासे महालक्ष्मी नमोऽस्तु ते पक्षीन्द्रवाहने देवि महालक्ष्मी नमोऽस्तु ते धान्यरूपे धान्यलक्ष्मी महालक्ष्मी लक्ष्मी नमोऽस्तु ते स्वर्णरूपे स्वर्णलक्ष्मी महालक्ष्मी नमोस्तु ते वित्तरूपे वित्तलक्ष्मी महालक्ष्मी नमोऽस्तु ते हरिप्रिये वेदरूपे महालक्ष्मी नमोऽस्तु ते फलरूपे फलधात्री महालक्ष्मी नमोऽस्तु ते निस्तुले निर्मले नित्ये महालक्ष्मी नमोऽस्तु ते रत्नरूपे रत्नलक्ष्मी महालक्ष्मी नमोऽस्तु ते क्षीररूपे क्षीरधात्रि महालक्ष्मी नमोऽस्तु ते वेदरूपे नादरूपे रूपे महालक्ष्मी नमोऽस्तु ते प्राणरूपे प्राणमूर्ते महालक्ष्मी नमोस्तु ते प्रणवानन्द महालक्ष्मी महा नमोस्तु ते ब्रह्मरूपे ब्रह्मधात्री महालक्ष्मी नमोस्तु ते जातवेदस्वरूपिण्ये महालक्ष्मी नमोस्तु ते आधारशुल्कनिलये महालक्ष्मी नमोऽस्तु ते सुषुम्ना सुशिरान्तस्थे महालक्ष्मी नमोऽस्तु ते योगानन्दप्रदायिण्ये महालक्ष्मी नमोऽस्तु सौन्दर्यरूपिणीं देवी महालक्ष्मी नमोस्तु ते सिद्धलक्ष्मि सिद्धरूपे महालक्ष्मी नमोऽस्तु ते सर्वसन्तोषसद्रूपे महालक्ष्मी नमोस्तु ते तुष्टिदे पुष्टिदे देवी महालक्ष्मी नमोऽस्तु ते राजा राजार्चितपदे महालक्ष्मी नमोऽस्तु ते सर्वस्वरूपे दिव्याङ्गि महालक्ष्मी नमोऽस्तु ते चरित्रे दिव्यशुद्धाङ्गे महालक्ष्मी नमोऽस्तु ते वेदगुह्ये शुभे देवी महालक्ष्मी नमोस्तु धर्मार्थकामरूपिण्ये महालक्ष्मी नमोऽस्तु ते मोक्षसाम्राज्यनिलये महालक्ष्मी नमोऽस्तु ते सर्वगम्य सर्वरूपे महालक्ष्मी नमोऽस्तु ते मोहिनीमोहरूपिण्ये महालक्ष्मी नमोऽस्तु ते पञ्चभूतान्तरालस्थे महालक्ष्मी नमोस्तु ते नारायणप्रियतमे महालक्ष्मी नमोऽस्तु ते कारणिकार्यरूपिण्ये महालक्ष्मी नमोस्तु ते अनन्ततल्पशयने महालक्ष्मी नमोऽस्तुते लोकैकजननी वन्दे महालक्ष्मी नमोऽस्तु ते शम्भुरूपे शम्भुमुद्रे महालक्ष्मी नमोऽस्तु ते ब्रह्मरूपे ब्रह्ममुद्रे महालक्ष्मी नमोऽस्तु ते ॐ अनाद्यनन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुं रूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं व्यक्ताव्यक्तस्वरूपेण कृत्स्नं व्याप्य व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं भक्तानन्दप्रदां पूर्णां पूर्णकामकरी परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम् अन्तर्यात्म्यात्मना विश्वमापुर्य हृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं भुक्तिं मुक्तिं च या दातुं संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम् सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम्